नमस्काराः बन्धवः सिद्धान्तकौमुद्याः तिङन्तप्रकरणान्तर्गते अदादिप्रकरण का पाठे अद्य पञ्चचत्वारिंशदधिकद्विशततमे सर्वेषां भवतां स्वागतम् अस्ति। विगते पाठे इणगतौ इति धातोः रूपाणि आशीर्लिङ् लकारपर्यन्तम् उक्तानि। लुट् लकारम् आरभ्य आशीर्लिङ् लकारपर्यन्तं रूपाणि उक्तानि। ततः अग्रे द्वौ लकारौ अवशिष्येते, लुङ् लकारः लृङ् लकारश्च। तत्र लुङि लकारे इणधातोः लुङि लकारे लुङः स्थाने प्रथम पुरुषैक्यवचने तिवादेशे अडागमं बाधित्वा आडागमे आ इ ल लस्य स्थाने तिवादेशे आ इ ति। अत्र धातोः इकारस्य स्थाने गा इति आदेशो भवति। तदर्थं सूत्रमस्ति इणो गा लुङि। लुङि लकारे इणः स्थाने गा इति आदेशो भवति। इणः इति षष्ठ्यैकवचनान्तं, गा इति प्रथमैकवचनान्तं, लुङि इति सप्तम्यैकवचनान्तम्। अत्र अनुवृत्तिः नास्ति। सूत्रस्य अर्थः सूत्रे एव स्पष्टः। इणः अर्थात् इणः स्थाने गा गा इति आदेशो भवति लुङि लकारे। अत्र लुङ् लकारः वर्तते, अतः इणः स्थाने गा इति आदेशो जातः। तर्हि किं रूपं जातम्? अ गा ति। पूर्वं गादेशो विधातव्यः। अतः अत्र गा धातोः हलादित्वात् आडजादीनाम् इति आडागमो न भवति, अपितु लुङ् लङ् दृङ् छोटु दात्तः इति अडागम एव। धातोः लुङि लकारे आगते प्रथमम् इणो गा लुङि इति सूत्रेण इणः स्थाने गादेशो विधातव्यः। गा ल इदानीं धातुः हलादिः जातः, अतः आडागमः न प्रवर्तते, अपितु अडागम एव। अ गा ल लकारस्य स्थाने तिपि अ गा ति। चिलि लुङि इति चिलौ, चिलेः स्थाने चिलेः सिच् इति सिच् आदेशो भवति। तस्य सिचः लुक् अस्ति। केन सूत्रेण? पूर्वं पठितम् अस्ति। गातिस्था घूपा भूभ्यः सिचः परस्मैपदेषु। तत्र गाति इत्यनेन अस्य इण् धात्वादेशस्य गा धातोर्ग्रहणम् अस्ति। गा धातोः परः यः सिच् तस्य लोपो भवति। यथा अभूत् इत्यत्र भवति तथैव अगात् इत्यत्रापि भवति। सिचो लुकि ते इकारस्य लोपे रूपं सिद्धं। किम्? अगात्। द्विवचने तसः तामि अगातां, बहुवचने झेर्जुषि अगा उस् उस्य पदान्तात् इति किं भवति? आकारात् उसि परतः किं भवति? पररूपम्। आकारस्य उकारस्य च स्थाने उकारः एकादेशो भवति। तेन रूपं भवति अगुः। अगात् अगाताम् अगुः, अगाः अगातम् अगात, अगाम् अगाव अगाम इति लुङि रूपाणि। धातुः अस्ति गा, परः प्रत्ययः अस्ति, धातोः अडागमः अस्ति। मध्ये धातु प्रत्यययोर्मध्ये यः सिच् आगतः स लुप्तः।
अग्रे लृङि लकारे यथा लृटि इ धातोः रूपम् एष्यति इत्यादि तथैव लृङि अपि तत्र विशेषः अस्ति आडागमः आटश्च इति वृद्धिः आकारस्य इकारस्य च वृद्धिः इकारस्य स्य प्रत्यये परे गुणो भवति इकारस्य एकारः त आकारस्य एकारस्य च स्थाने वृद्धिः ऐकारः इवादीनां इकारादेर्लोपः तशादीनां स्थाने कामादिः आदेशः अतः रूपाणि भवन्ति ऐष्यत् ऐष्यताम् ऐष्यन् ऐष्यः ऐष्यतम् ऐष्यत ऐष्यम् ऐष्याव ऐष्याम एवं च इण धातोः सर्वेषु लकारेषु सर्वाणि रूपाणि निगदितानि। अत्र इणो गा लुङि इति सूत्रानन्तरं लिखितम् अस्ति गातिस्थेति सिचो लुक् अगात् अगाताम् अगुः प्रथम पुरुषे त्रिषु वचनेषु रूपं लिखितं तथैव अग्रे ऊहनीयम्। अग्रे धातुः अस्ति इङ् अध्ययने अस्य कृते उपरि लिखितम् इङ् तु आत्मनेपदी इङ् धातुः ङित् वर्तते तङित्वात् अनुदात्तङित आत्मनेपदम् इति आत्मनेपदं जायते। नित्यम् अधिपूर्वः अस्य धातोः प्रयोगः अधिपूर्वकस्यैव भवति। नित्यम् उपसर्गं विना अधिं विना अस्य प्रयोगो नास्ति। अधिपूर्वकः एव अयं धातुः प्रयुज्यते। तेन लटि रूपाणि भवन्ति अधीते अधीयाते अधीयते। कथं भवन्ति एतादृशानि रूपाणि? इङ् धातोः लटि लटः स्थाने प्रथम पुरुषैकवचने तादेशे इत कर्तरि शप् इति शपि शपो लुकि प्रत्ययस्य टेः टित आत्मनेपदानां टेरे इति एत्वे इ ते इति रूपं जातम्। अत्र अधि इति उपसर्गः योजनीयः। अधि इते उपसर्गस्य इकारस्य धातोश्च इकारस्य दीर्घो भवति। किं रूपं जातम्? अधीते। द्विवचने आतामि इ आताम् आतामः टेः आमः एत्वे इ आते। अत्र अधि इ आते इत्यस्याम् अवस्थायां प्रथमम् अधि इति इकारस्य धातोः इ इत्यस्य च इकारस्य दीर्घो न भवति अपितु दीर्घं बाधित्वा प्रथमम् आङ्गत्वात् किं भवति? आतामि परे धातोः इकारस्य इयङ् आदेशो भवति। गुणस्तु निषिध्यते ङित्वात्। आत्मनेपदे सर्वे प्रत्ययाः ङितः सन्ति। ङित्वात् गुणो न भवति। गुणाभावे अचिष्णु धातु ब्रुवाम् इति यणादेशापवादः इयङ् भवति। इयङि कृते किं रूपं जातम्? इय आते सम्मेलने इयाते। इदानीम् अधि इति उपसर्गेण सह अधि इयाते इत्यत्र सवर्णदीर्घे किं रूपं जातम्? अधीयाते। यदि पूर्वम् अधि इति उपसर्गस्य धातोः इकारस्य च दीर्घः स्यात् तदा इदं रूपं सिद्ध्येत्। न सिद्ध्येत्। तर्हि किं रूपं भवेत्? दीर्घे कृते अधि आते इयङि अधियाते ह्रस्वः स्यात्। इष्टं रूपम् अस्ति अधीयाते। तेन पूर्वम् इयङ् आदेशो भवति पश्चात् उपसर्गेण सह दीर्घादेशो भवति। यथा द्विवचने तथैव बहुवचने अपि झस्य अदादेशे तत्रापि अत इति प्रत्यये परे धातोः इकारस्य इयङ् आदेशे इय
अत टेह एत्वे ईयते अधि इति उपसर्ग योगे अधि ईयते सवर्ण दीर्घे अधीयते। एवं च प्रथम पुरुषे त्रिषु वचनेषु रूपाणि जातानि अधीते अधीयाते अधीयते। मध्यम पुरुषैक वचने थासः से इत्यादेशे ई से इकारात् परस्य प्रत्ययसकारस्य षत्वे ईशे इति रूपम अधि इत्यनेन सह सवर्ण दीर्घे अधीर्षे। द्विवचने यथा प्रथम पुरुष द्विवचने तथैव मध्यम पुरुष द्विवचने आथामे अपि टेह एत्वे धातोः इयङ् आदेशे ततः सवर्ण दीर्घे अधीयाते। ध्वमि टेह एत्वे ई द्वे इति रूपम अधि इति उपसर्गेण सह योगे सवर्ण दीर्घे अधीध्वे। उत्तम पुरुषैक वचने इति धातुः अस्ति ई प्रत्ययः अस्ति ई ई प्रत्ययस्य इकारस्य एत्वं टित आत्मनेपदानां टेरे ई एकारे परे धातोः इकारस्य इयङ् अचिष्णु धातुभ्रुवां योरियङ् गौ ईय ए ये तत्र अधि इति उपसर्गयोगे अधि ये सवर्ण दीर्घे अधीये। द्विवचने बहुवचने च वहौ महौ च टेह एत्वे ई वहे ई महे अधि इति उपसर्गेण सह सवर्ण दीर्घे अधीवहे अधीमहे। एवं च अध्ययनार्थकस्य अस्य इङ् धातोः लटि रूपाणि साधितानि तानि सन्ति अधीते अधीयाते अधीयते अधीर्षे अधीयाते अधीद्वे अधीये अधीवहे अधीमहे। सः किम् अधीते? सः व्याकरणम् अधीते। तौ किम् अधीयाते? तौ व्याकरणम् अधीयाते। ते किम् अधीयते? ते व्याकरणम् अधीयते। त्वं किम् अधीषे? अहं व्याकरणम् अधीये। युवां किम् अधीयाथे? आवां व्याकरणम् अधीवहे। यूयं किम् अधीध्वे? वयं व्याकरणम् अधीमहे। एवं प्रयोगाः भवन्ति। लटि लकारे रूपाणि उक्तानि, इदानीं लिटि लकारे रूपाणि वक्तव्यानि। इङ् धातोः लिटि लकारे गाङ् आदेशो भवति। गाङ् आदेश विधायकं सूत्रमस्ति गाङ् लिटि। गाङ् लिटि इति सूत्रं पदद्वयं वर्तते। गाङ् इति प्रथमैकवचनान्तं, लिटि इति सप्तम्यैकवचनान्तम्। अत्र पूर्वसूत्रात् इङश्च इत्यस्मात् इङः इति पदम् अनुवृत्तम्। अतः सूत्रार्थो भवति इङो गाङ् स्यात् लिटि। इङः धातोः स्थाने गाङ् इति आदेशो भवति लिटि लकारे। तत्र अग्रे यः अर्थः उक्तः तद्विषये विवरणं वक्तव्यं लावस्थायां विवक्षिते वा। लिटि इत्यस्य अर्थः कृतः लावस्थायाम् एकः, अन्यः अर्थः कृतः विवक्षिते वा। लिटि विवक्षिते वा। लिटो विवक्षायां वा लावस्थायां वा किं भवति? इङो गाङादेशो भवति। लिटि इत्यस्य लावस्थायाम् अयमर्थः, विवक्षिते वा अयमर्थः किमर्थं कृतः इति विचारविषयः। लिटि इत्यस्य लिटि परे एतादृशः एव अर्थः कर्तव्यः, लावस्थायाम् एव, अथवा लिटि विवक्षिते एव गाङ् आदेशो भवति। एतादृशः अर्थः किमर्थं विवृतः?
इति प्रश्नः मनसि आयाति। यदि आयाति तर्हि तस्य उत्तरं देयं। किम् उत्तरं? यदि लिटि परे अर्थात लीडादेशे परे एतादृशः अर्थः स्वीक्रियेत तदा किं भविष्यति? इङ् धातोः लिटि लकारे लिटः स्थाने प्रथम पुरुषैकवचने तादेशे तस्य स्थाने लिटस्तजयोरेशिरेच इति एषादेशे अनुबन्धलोपे किं रूपं जातम्? इ ए। इ ए अस्याम् अवस्थायां कार्यद्वयं प्राप्तं। किं किं? लिटि धातोरनभ्यासस्य इति लिटि लकारे धातोर्द्वित्वम् अपि प्राप्तं। किंच गाङ् लिटि इति सूत्रेण गाङ्गादेशोऽपि प्राप्तः। तत्र किं कर्तव्यं? द्वित्वं वा विधातव्यं, गाङ्गादेशो वा विधातव्यः। तत्र निर्णायकं किमस्ति सूत्रं? दुर्वचने चे द्वित्वनिमित्ते अचि परे अच आदेशो न स्यात् द्वित्वे कर्तव्ये। यदि द्वित्वं कर्तव्यम् अस्ति यावत् पर्यन्तं द्वित्वं विधातव्यम् अस्ति तावत् पर्यन्तम् अजादेशो न भवति, अचः स्थाने आदेशो न भवति। तस्मिन् द्वित्वनिमित्ते अचि परे, यदा द्वित्वनिमित्तम् अच परः अस्ति तदा तस्मिन् परे सति। अत्र द्वित्वनिमित्तम् अच वर्तते। कः? ए। तस्य स्थाने यः एष आदेशः तद्द्वित्वनिमित्तं। द्वित्वनिमित्तं किम् अस्ति? लिट्। लिटि धातोरनभ्यासस्य लिटः आदेशः तस्य आदेशः एष। अयम् एकारः द्वित्वनिमित्तं वर्तते, अच वर्तते। द्वित्वनिमित्ते अचि परतः यः अजादेशः प्राप्तः। कः अजादेशः? इङः स्थाने गाङ्गादेशः। अच वर्तते धातोः इकारः, तस्य स्थाने प्राप्तः अस्ति गाङ् आदेशः। अयं गाङ्गादेशः अजादेशः अस्ति। अत्र च द्वित्वनिमित्तं यः अच् स अच् निमित्तं वर्तते गाङ्गादेशे। गाङ्गादेशे निमित्तं वर्तते। कः? एकारः। स एकारः द्वित्वे अपि निमित्तं वर्तते। द्वित्वे निमित्तं यत् अजरूपं तस्मिन् अजरूपे परे सति अजादेशो न भवति। किं पर्यन्तं? द्वित्वपर्यन्तम्, अर्थात पूर्वं द्वित्वं भवति पश्चात् अजादेशो भवति। तेन किं भविष्यति? गाङ्गादेशं बाधित्वा पूर्वं द्वित्वं भविष्यति। इ धातोः द्वित्वे इ ए। इदानीं गाङ् लिटि इत्यनेन ए इति लिटि परतः उत्तरखण्डस्य इकारस्य गाङ्गादेशो भविष्यति। तदा किं रूपं भविष्यति? इ गा ए। धातोः आकारस्य आतो लोप इति च इति लोपे किं रूपं जातम्? इ ग ए सम्मेलने इगे। अधि इति उपसर्गयोगे अधि इति इकारस्य इगे इति इकारस्य सवर्णदीर्घे किं रूपं जातम्? अधिगे। इदम् अनिष्टं रूपम् अस्ति। इष्टं रूपं किम् अस्ति? अधिजगे। तत् कथं साधयितुं शक्यते? लिटि इत्यस्य लावस्थायाम् इत्यर्थं विधाय, अथवा लिटि विवक्षिते इत्यर्थं विधाय। भाष्ये विवृतौ इमौ अर्थौ लावस्थायाम् इति वार्तिकृन्मतं, लिटि विवक्षिते इति भाष्यकृन्मतम्। प्रथमः यः अर्थः लावस्थायां तदनुसारं प्रक्रिया साधनीया। लावस्थायाम् अर्थात लकारस्य स्थाने ताद्यादेशात् प्रागेव इ धातोः लिटि आगते अनुबन्धलोपे इ ल अस्याम् एव अवस्थायां
गांग लिटि इति सूत्रेण इंगः स्थाने गांगादेशः कर्तव्यः। अत्र तु द्विर्वचने च इति सूत्रं न प्रवर्तते। कुतो न प्रवर्तते? तस्य सूत्रस्य अर्थः द्वित्वनिमित्ते अचि परे। अत्र तु द्वित्वनिमित्तम् अच नास्ति, द्वित्वनिमित्तम् अस्ति ल, ल अच नास्ति। अतः द्वित्वनिमित्ताच् परकत्वाभावात् द्विर्वचने च इत्यस्य प्रवृत्तिर्न भवति, अपितु इंगः स्थाने निर्विघ्नं गांगादेशः प्रवर्तते। गांगादेशः जातः गा ल इदानीं लस्य स्थाने तादेशः तस्य स्थाने एषादेशः गा ए इदानीं लिटि धातोः इति द्वित्वं कर्तव्यं। गा गा ए पूर्वस्य अभ्यास संज्ञायां ह्रस्वः इति आकारस्य ह्रस्वे गगा ए गकारस्य कुहोश्चु इति चित्वे जकारे ज गा ए आतो लोप इति च इति धातोः आकारलोपे जग ए सम्मिलने जगे अधि इत्युपसर्गयोगे अधिजगे इति इष्टं रूपं सिद्धं। कदा सिद्धं? लावस्थायाम् इत्यर्थे कृते। एवमेव भाष्यकृन् मतम् अस्ति लावस्थायाम् इत्यपि किमर्थं वक्तव्यं? लिटि विवक्षिते एव, अर्थात लिटः उत्पत्तेः प्रागेव गांगादेशः। यदा इंग धातोः लिट् लकारः विवक्षितः न तु विहितः तदैव लिटः विधानात् प्रागेव। इंग धातुः अस्ति, लिट् लकारः विवक्षितः अस्ति, तदा लिट् लकारस्य आगमनात् प्रागेव इंगः स्थाने गांगादेशो भवति। तत्र तु दुर्वचनस्य काचन दुर्वचने च इत्यस्य काचन कथैव नास्ति। द्वित्वनिमित्तं किमपि अस्त्येव न। गांगादेशे कृते तदनन्तरं लिटि लकारे आगते लिटः स्थाने तादेशे तस्य स्थाने एषादेशे गा ए धातोर्द्वित्वादिकार्ये जगे इति रूपं साधयित्वा अधि इत्युपसर्गयोगे अधिजगे इति रूपं सिद्धम्। एवं च लिटि रूपाणि भवन्ति अधिजगे अधिजगाते द्विवचने आते इत्यस्मिन् परे, तथैव आकारलोपः बहुवचने अधिजगिरे, मध्यम पुरुषैकवचने थासः स्थाने से इत्यादेशे तस्य इडागमे क्रादिनियमेन इडागमे धातुः अनिट् वर्तते। अनिट्त्वेपि लिटि लकारे क्रीश्री भ्रीव्री स्तोद्रु सृष्टवो लिटि इति नियमेन क्रादिभिन्नानां भवति इडागमः। अतः से इत्यस्य इडागमे अधिजगा ईसे आकारस्य लोपे से प्रत्ययावयवसकारस्य षत्वे रूपं भवति अधिजगिषे। द्विवचने अधिजगाथे, बहुवचने ध्वमः अपि इडागमे तत्रापि आकारलोपे अधिजगिध्वे। उत्तम पुरुषैकवचने इटः स्थाने एत्वेन अधिजगा ए आकारलोपे अधिजगे। द्विवचने अधिजगिवहे, बहुवचने अधिजगिमहे। एवंच लिटि सर्वाणि रूपाणि जातानि अधिजगे अधिजगाते अधिजगिरे अधिजगिषे अधिजगाते अधिजगिद्वे अधिजगे अधिजगिवहे अधिजगिमहे। लुटि तो किंचिदपि विशिष्ट कार्यं नास्ति। धातोः अनिट्कत्वात् तासेः प्राप्तस्य इडागमस्य निषेधो भवति। तासि परे धातोर् गुणो भवति, इकारस्य एकारः एता इति रूपं सिद्ध्यति। अधि इति उपसर्गयोगे अधियता यणि अध्येता, अध्येता अध्येतारौ अध्येतारः, अध्येतासे अध्येतासाथे अध्येताद्वे अध्येताहे अध्येतास्महे अध्येतास्महे। तद्वत् लिटि अपि स्य प्रत्यये स्यस्य इडागम निषेधे स्ये परे धातोः गुणे इकारस्य एकारे एस्य ते सकारस्य षत्वे एष्यते अधि इति उपसर्गयोगे यणि
अध्येष्यते अध्येष्येते अध्येष्यन्ते अध्येष्यसे अध्येष्येथे अध्येष्यध्वे अध्येष्ये अध्येष्यावहे अध्येष्यामहे इति लिटिरूपाणि अध्येष्यते य इमं धर्म्यं संवादमावयोः अस्ति पंक्तिः कुत्रापि कुत्र अस्ति यः आवयोः इमं संवादम् अध्येष्यते कः वदति कं प्रति वदति भगवान् कृष्णः अर्जुनं प्रति अध्येष्यते य इमं धर्म्यं संवादम् आवयोः आवयोः कृष्णार्जुनयोः इमं संजातं संवादं यः अध्येष्यते इङ् धातोः दृटिलकारे रूपं प्रथम पुरुषैकवचने भवति अग्रिमेषु लकारेषु रूपाणि अन्यस्मिन् पाठे वक्ष्यन्ते अत्रैव पाठविरामः। ओम शान्ति शान्ति शान्ति।